विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूत्कृद्भुतप्रद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रोऽध्यक्षर एव च योगो योगविदान्नेता प्रधान पुरुषेश्वरः नारसिंह श्रीमान् केशव पुरुषोत्तमः सर्वशिवस्थाणुर्भूतादिनिधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वन् अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्तष्टस्तविष्टोस्तविरो ध्रुवः अग्राह्यः शाश्वतप्रश्नो लोहिताक्ष प्रतर्दनः प्रभुतस्त्रिकुब्धान पवित्रं मङ्गलं परम् ईशानः प्राणदो प्राणो ज्येष्ठः श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षक्रतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहं संवत्सरो व्यालप्रत्यय सर्वदर्शनः आजः सर्वेश्वरः सिद्धिः सिद्धिः सर्वादिरच्युतः प्रशाकप्रिमेयात्मा सर्वयोगविनिसृतः वसुर्वसुम्नः सत्यः समात्मा सम्मिति समः वसुर्वसुम्नः सत्यः समात्मा सम्मिति समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रभौषीरा बभ्रु विश्वर्यो निश्चितिश्रवः अमृतः शाश्वतस्थाणुर्वर्रारोहो महातपः सर्वगः सर्वविद्भाणुर्विश्वक्षेणो जनार्दनः वेदो वेदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्भुजः राज्यष्णुर्भोजनं भोक्ता सहिष्णुरजगदादिजः अनोघविजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्र वामनः प्रांशुर अमोघ शुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेद्य सदा योगी वीरः मादो मधुः अतीन्द्रियो महामायो मोहोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिरेशो वपुः श्रीमान् अमयात्मा महादृधृक् महेश्वासो महीभरता श्रीनिवासान् सताङ्गतिः अनिरुद्धस्रानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्धर्मणो हंसः सुपर्णो वा भुजगौत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्यु सर्वद्रक्सिंहः सन्धाता सन्धिमानस्थिरः अजो दुर्मशनश्चास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्त्रग्विवाचस्पतिरुदारधि अग्रणिर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् अवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहं संतर्को वह्निरनिलो धरणिधरः सुप्रसादः प्रसन्नात्मा विश्वदृग् विश्वभुक् विभुः सत्कर्ता सत्कर्ता दुर्जन्मुर्नारायणो नरः असंख्यो प्रमेयात्मा विशिष्ट श्रेष्ठ पृच्छिची सिद्धार्थ सिद्धि संकल्प सिद्धि सिद्धि साधनः वृषाहि वृषभो विष्णुर्वृषप्रभा वृषोदरः वर्धनो वर्धमानश्च विभक्तः श्रुतिसागरः सुभुजो धुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूप भद्रूपः शिपिविष्ट प्रकाशनः ओजस्तेजोदितिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुरभास्करदुतिः
अमृतांशभो भो भानुश्च शशबिन्दुः सुरेश्वरः औषधे जगतस्येतु सत्यधर्म पराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रत्प्रभुः युगादिकृत गावार्तो नैकमायो महाशनः अदृश्य व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशेषखण्डी नहुषो वृषा क्रोधः क्रोधकर्ता विश्वबाहु महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपानिधिर्धिष्ठानः अप्रमतः प्रतिष्ठितः स्कन्दः स्कन्दरो दूर्यो वरदो वायुवाहनः वासुदेव बृद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तार शूरशौरी जनेश्वरः अनुकूलशताव्रतः पद्मिनिभीक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भ शरीरभृत् महाधिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शर्भो भीमः समयज्ञो हविर्हरिः सर्वलक्षणो लक्ष्मीवान् समन्तिञ्जयः विक्षरो रोहितोर्मार्गो हेतुर्दामोदरः महीधरो महाभागो वेगवान् मिताक्षणः उद्भवक्षोभणो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थान स्थान दो ध्रुवा पराधि परमस्पष्टस्तुष्ट पुष्टक्षुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुष प्राणः प्राणद प्रणव प्रथु हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शन काल परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्राम विश्वदक्षिणः विस्तार स्थावर स्थाणुं प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अन्निर्विनस्थ विष्णो भूधर्मो धर्मयुपो महामकः नक्षत्रनेमि नक्षत्रि क्षम क्षाम समीहनः यज्ञ यज्ञो महेजश्च क्रतुः सत्रा सताङ्गतिः सर्वदर्शिर्विमुखात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोष सुकतः सुरत् मनोहरो जित क्रोधो वीरबाहु विदारणः स्वापन स्ववेशो व्यापी नैकात्मा नैककर्म कृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्म कृद्धर्मी सदसत्तक्षरमक्षरम् आविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभ्यस्तनेमि सस्वस्त सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपः मृतः सोमः पुरुजित् पुरुषोत्तमः विनयजय सत्यसन्धो दाशरः सात्वतां पतिः जीवो विनेता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा मोहोद्धीशयोऽन्तकः अजोमरहारः स्वभावो जिता मित्रः प्रमोदनः अनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यो रतजो मेदिनीपतिः त्रिपद त्रिदशाध्यक्षो महाशङ्खकृताङ्कृतः महावरावो गोविन्दः सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्र गदाधरः वेदास्वाङ्गजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुरगतिसत्तमः सुधन्वा खण्ड परशुर्दारुणो द्रविणप्रदः दिविस्प्रक् सर्वद्रग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामग साम
निर्वाण भेषजं भीषक संन्यासकक्षमो शान्तो निष्ठा शान्तिपरायणम् शुभांग शान्तिदस्पृष्टा कुमदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्तिनिवृत्तात्मा संक्षेप्ता से मकृच्छिवा श्रीवत्सवक्ष श्रीवास श्रीपति श्रीमंतावरः श्रीधः श्रीश श्रीनिवास श्रीनिधि श्रीभावनः श्रीधर श्रीकर श्रेय श्रीमल्लोकत्रयाश्रयः स्वक्ष स्वंगशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सतकीर्तिच्छिन्न संशयः उदीर्णः सर्वतो चक्षुर् अनिशः स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः आर्चिष्मानर्चित्कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मिति विक्रमः कालनेमिनिहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशव केश्यः हरिः कामदेवः कामपालः कामिकान्तकृतागमः अणदिशो वपुर्विष्णुर्वीरनन्तो धनञ्जयः ब्रह्मणो ब्रह्मकद्ब्रह्मा ब्रह्मा ब्रह्मा विवर्धनः ब्रह्मविद्ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरसुगुणाहविः सद्गतिः सत्कृतिः सत्ता सदभूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवो सर्वासु निलयो नलः दर्पः दर्पतो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिर्मान् अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः एकनैकसव्वककै यत्तत्परमनुत्तमम् लोकबन्धुर्लोकनाथो माधो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो धृताशीरश्चलश्चलः अमानिमानदो मन्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधतो धन्यः सत्यमेधाधराधरः तेजो वृक्षोदतीधरः सर्वशस्त्रभृतावरः पग्रहो निग्रहो व्यग्रो नैकशङ्को गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूश्चतुर्गतिः चतुरात्मा चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरितिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गलोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवो सुन्दरो सुन्दो रत्ननाभः सुलोचनः अर्को वाजशर्षङ्गी जयन्त सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागेश्वरेश्वरः महारुद्रो महागर्तो महाभूतो महानिधिः कुमदः कुन्दर कुन्दः पर्जन्यः पावनो नीलः अमृतांशमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः स्मृतः सिद्धिः शत्रुजिशत्रुतापनः न्योग्रोधो दुम्बरो शश्वतः चाणुरान्ध्रनिषूदनः सहस्रचिः सप्तजिह्वा सप्तेदा सप्तवाहनः अमूर्तिर्नभो चिन्तो भयकृद्भयनाशनः अन्नुर्वत्कृशस्थूलो गुणब्रह्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राङ्गोंशवंशवर्धनः
भारभूतकथितो योगी योगिशः सर्वकामदः आश्रमश्रमणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसहो नियन्ता नियमो यमः सत्ववान् सात्विकी सत्यः सत्यधर्मपरायणः अभिप्राय प्रियार्होरः प्रियकृति प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्भुग्भुवि विभुः रविर्विलोचनः सूर्यः सवितारविलोचनः अनन्तो भोक्ता सुखदो नैकजोऽग्रजः अन्निर्विण्णः सदा महर्षि लोकाधिष्ठानमद्भुतः सनातनः तमः कपिलः कपिरप्ययः स्वास्ति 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 भुक् स्वास्ति दक्षिणः रुद्रोः कुण्डली चक्री विक्रमूर्जित शासनः शब्दातिक शब्दसः शशिरः शर्वरीकरः अक्रूरोपेशलो दक्षो दक्षिणक्षमिनां वरः विद्वतमो वीतभय पुण्यश्रवणकीर्तनः उत्तरणो दुष्कृतिः पुण्यदुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितुर्मन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरोरुचिराङ्गन्धः जननो जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वर्गसत्पदाचार प्राणदः प्रणवः पणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः प्रमा भूगर्भस्वरुस्तारः सविता प्रपितामह यज्ञो यज्ञोपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृत् यज्ञकृद् यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञान्तकृतज्ञगुह्य अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानसामगायनः देवकीनन्दनः स्रष्टा क्षितिशपापनाशनः शङ्खबृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः तथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खबृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः तथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः ॐ नमो इति ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययपुरुषस्साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्फिककुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठश्रेष्ठ प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः असंवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वस्वर सिद्ध सिद्धि सर्वादिरच्युतः पुरुषा कपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमनः सत्य समात्मा समितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः
रुद्रो बहुशिरा बभ्रुर्विश्वयोनिश्चुचिश्रवाः अमृतशाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्तविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंष्टचतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुरमोघः शुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो मोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्विदुः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणिर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अह संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्युचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिपिविष्टप्रकाशनः ओजस्तेजो द्युतिधर प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुशशबिन्दुसुरेश्वरः औषधैर्जगतस्तेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्ट शिष्टेश्च शिखण्डी नौषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रथित प्राण प्राणदो वासवानुजः अपारनिधिरधिष्ठानम् अप्रमत्त प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तार शूरशौरिर्जनेश्वरः अनुकूलशतावर्त पद्मी पद्मनव्यग्निभेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरवृत् महर्दिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजा अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः भिक्षरो रोहितो मार्गो हेतुर्दामोदरः स महीधरो महाभागो वेगवान् विताशनः उद्भवक्षोभणो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः परधि परमस्पष्टस्तुष्टपुष्टशुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणद प्रणवपृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुसुदर्शनकाल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्थाणुं प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री शमः क्षामः समीयनः यज्ञयुज्यो महेशश्च क्रतुस्तत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनस्वशो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वस्ति रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्ति नेमिस्तत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः
उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूत हृद्गोप्ता कपीन्द्रो भूरिलक्षिणः सोमपो भृतपः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धो दाशारस्तात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमा अम्बो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपति त्रिपद श्रीदशाध्यक्षो महाशुङ्गकृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोऽच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुर्दारुणो द्रविणप्रदः दिवि स्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामासामगस्ताम निर्वाणं भेषजं विशक् संन्यासकृच्छमशान्तो निष्ठा शान्तिपरायणं शुभांग शान्तिदस्रष्टा कुमुदकुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतांवरः श्रीधर श्रीश श्रीनिवास श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमौलोकत्रयाश्रयः पक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्ण सर्वतच्चक्षुर् अनीश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमि वीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिस्तत्कृतिस्तत्ता सद्भूतिस्तत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासस्सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृक्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकः स वक्तकिं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चन्दनांगदी वीरः विषमशून्यो घृताशीरचलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकदुः सुमेधा मेधजोधन्यः सत्यमेधाधराधरः तेजो वृषो धुतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्विभुश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविधेयकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः वाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमा उद्भवः सुन्दरः सुन्दो रत्ननाभस्तुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दु रक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः स्थूलवः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः न्यग्रोधोदुम्बरो श्वत्थश्चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमक्षमणक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः
अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायप्रियार्होरः प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्ति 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 भुक् स्वस्ति दक्षिणः रौद्रकुण्डली चक्री विक्रमयूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापहः चतुरस्रोगवीरात्मा विदिशो व्याधिशो दिशः अनादिर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो दाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचार प्राणदत्प्रणवपणः प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृत् यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यम् अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दनश्रेष्ठा क्षितीशपापनाशनः शङ्खवृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खवृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नमः इति। जय श्री कृष्ण।